श्री आदित्यकवचम्। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः। आदित्यो देवता मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् जपाकुसुमसङ्कासम् द्विभुजम् पद्महस्तकम् सिन्दूराम्बरमाल्यम् च रक्तगन्धानुलेपनम् माणिक्यरत्नखचितसर्वाभरणभूषितम् सप्ताश्वरथवाहम् तु मेरुम् चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यम् घृणिभिः परिसेवितम् ध्यायेत् पठेत् सुवर्णाभम् सूर्यस्य कवचम् मुदा। अथ कवचम् घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणम् पातु सदा भानुः मुखम् पातु सदा रविः जिह्वाम् पातु जगन्नेत्रः कण्ठम् पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु सक्थिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलम् वपुः आदित्यकवचम् पुण्यमभेद्यम् वज्रसन्निभम् सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थम् ध्यायेदादित्यमण्डलम् आदित्यमण्डलस्तुतिः अनेकरत्नसंयुक्तम् स्वर्णमाणिक्यभूषणम् कल्पवृक्षसमाकीर्णम् कदम्बकुसुमप्रियम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यम् पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णम् ससुवर्णतोयम् सकुङ्कुमाभम् सकुशम् सपुष्पम् प्रदत्तमादाय च हेमपात्रे प्रशस्तनादम् भगवन् प्रसीद इति श्री आदित्यकवचम्।